दशमस्कन्धः अथ त्रयोविंशोऽध्यायः 23rd chapter गोपाऊचुः राम राम महावीर्य राम राम महावीर्य राम राम महावीर्य दुष्ट निबर्हण कृष्ण दुष्ट निबर्हण कृष्ण दुष्ट निबर्हण वै बाधते क्षुण्णः एषा वै बाधते क्षुण्णः एषा वै बाधते क्षुण्णः शान्तिं कर्तुमर्हतः शान्तिं कर्तुमर्हतः तच्छान्तिं कर्तुमर्हतः गोपाऊचुः राम राम महावीर्य कृष्ण दुष्ट निबर्हण एषा वै बाधते क्षुण्णः तच्छान्तिं कर्तुमर्हतः उवाच श्रीशुकोवाच श्रीशुकोवाच ज्ञापितो गोपैः विज्ञापितो गोपैः इति विज्ञापितो गोपैः भगवान् देवकी सुतः भगवान् देवकी सुतः भगवान् देवकी सुतः ताया विप्रभार्यायाः भक्ताय विप्रभार्यायाः भक्ताय विप्रभार्यायाः प्रसीदन् इदमब्रवीत् प्रसीदन्निदमब्रवीत् श्रीशुकोवाच इति विज्ञापितो गोपैः भगवान् देवकी सुतः भक्ताय विप्रभार्यायाः प्रसीदन्निदमब्रवीत् तया तदेव यजनम् प्रयातदेव यजनम् प्रयातदेव यजनम् ब्राह्मणा ब्रह्मवादिनः ब्राह्मणा ब्रह्मवादिनः ब्राह्मणा ब्रह्मवादिनः तदेव यजनम् तत्र आङ्गिरसं नाम सत्रमागिरसं नाम सत्रमागिरसं नाम हसते स्वर्गकाम्यया यासते स्वर्गकाम्यया यासते स्वर्गकाम्यया प्रयातदेव यजनम् ब्राह्मणा ब्रह्मवादिनः सत्रमागिरसं नाम यासते स्वर्गकाम्यया तत्र गत्वा उदनं गोपा तत्र गत्वा उदनं गोपा तत्र गत्वा उदनं गोपा ततास्मद्विसर्जिताः याचकास्मद्विसर्जिताः याचकास्मद्विसर्जिताः जयन्तो भगवत कीर्तयन्तो भगवत कीर्तयन्तो भगवत आर्यस्य मम चाभिधाम् आर्यस्य मम चाभिधाम् आर्यस्य मम चाभिधाम् तत्र गत्वा उदनं गोपा याचकास्मद्विसर्जिताः कीर्तयन्तो भगवत आर्यस्य मम चाभिधाम् यादिष्टा भगवता इत्यादिष्टा भगवता इत्यादिष्टा भगवता याचन्त ते तथा गत्वा याचन्ते तथा गत्वा याचन्ते तथा अञ्जलिपुटा विप्रान् कृताञ्जलिपुटा विप्रान् कृताञ्जलिपुटा
विप्रान् दण्डवत्पतिता भुवि दण्डवत्पतिता भुवि दण्डवत्पतिता भुवि इत्यादिष्टा भगवता तत्त्वायासन्दते तथा कृताञ्जलिपुटा विप्रान् दण्डवत्पतिता भुवि भूमिदेवा शृणुत हे भूमिदेवा शृणुत हे भूमिदेवा शृणुत तस्यादेशकारिणः कृष्णस्यादेशकारिणः कृष्णस्यादेशकारिणः आप्तान् जानीत भद्रं वो प्राप्तान् जानीत भद्रं वो प्राप्तान् जानीत भद्रं वो गोपानो रामचोदितान् गोपानो रामचोदितान् गोपानो रामचोदितान् हे भूमिदेवा शृणुत कृष्णस्यादेशकारिणः प्राप्तान् जानीत भद्रं वो गोपानो रामचोदितान् चारयन्तौ अविदूर ओदनम् काश्चारयन्तो अविदूर ओदनम् काश्चारयन्तो अविदूर ओदनम् अच्युतौ बोलशतो बुभुक्षितौ रामाचितो बोलसतो बुभुक्षितो रामाचितो बोलसतो बुभुक्षितो तयोर्द्विजा ओदनमर्तिनोर्यदि तयोर्द्विजा ओदनमर्चिनो यदि तयोर्द्विजा ओदनमर्चिनो यदि श्रद्धा च वो यच्छत धर्मवित्तमाः श्रद्धा च वो यच्छत धर्मवित्तमाः श्रद्धा च वो यच्छत धर्मवित्तमाः काश्चारयन्तोऽपविदूरबोधनम् रामाच्युतो बोलशतो बुभुक्षितो तयोर्द्विजा ओदनमर्चिनो यदि श्रद्धा च वो यच्छत धर्मवित्तमाः ईशाया पशुसंस्थायाः ईशाया पशुसंस्थायाः ईशाया पशुसंस्थायाः पुत्राम् अन्याश्च सत्तमाः सौत्रामन्याश्च सत्तमाः सौत्रामन्याश्च सत्तमाः अन्यत्र दीक्षितस्यापि अन्यत्र दीक्षितस्यापि अन्यत्र दीक्षितस्यापि आनम् अष्टन् हि दुष्यति आनमष्टं हि दुष्यते आनमष्टं हि दुष्यते दीक्षाया पशुसंस्थायाः सौत्रामन्याश्च सत्तमाः अन्यत्र दीक्षितस्यापि आनमष्टं हि दुष्यते ते भगवद्याज्ञाम् ये भगवद्याञ्चाम् नन्तोऽपि न शुश्रुवुः शृण्वन्तोऽपि न शुश्रुवुः शृण्वन्तोऽपि न शुश्रुवुः राशा भूरि कर्माणः क्षुद्राजा भूरि कर्माणः क्षुद्राजा भूरि कर्माणः वृद्धमानिनः बालिशा वृद्धमानिनः बालिशा वृद्धमानिनः इति ते भगवद्याञ्चाम् शृण्वन्तोऽपि न शुश्रुवुः क्षुद्राजा भूरि कर्माणः बालिशा वृद्धमानिनः कालपृथक् द्रव्यम् देशकालपृथग्द्रव्यम् देशकालपृथग्द्रव्यम् तन्त्रऋत्विजोऽग्नयः मन्त्रतन्त्रविद्योऽग्नयः मन्त्रतन्त्रविद्योऽग्नयः तथा यजमानश्च देवता यजमानश्च देवता यजमानश्च
धर्मश्च यन्मयः धर्मश्च यन्मयः देशकालपृथग्द्रव्यम् मन्त्रतन्त्रविद्योऽग्नयः देवता यजमानश्च तद्धर्मश्च यन्मयः परमं साक्षात् ब्रह्म परमं साक्षात् ब्रह्म परमं साक्षात् अन्तं मधोक्षजम् भगवन्तं मधोक्षजम् भगवन्तं मधोक्षजम् दृष्ट्या दुष्प्रज्ञा मनुष्यदृष्ट्या दुष्प्रज्ञा मनुष्यदृष्ट्या दुष्प्रज्ञा आत्मानो न मेनिरे मद्यात्मानो न मेनिरे मद्यात्मानो न मेनिरे तं ब्रह्म परमं साक्षात् भगवन्तमधोक्षजम् मनुष्यदृष्ट्या दुष्प्रज्ञा मद्यात्मानो न मेनिरे यदोमिति प्रोचुः अतेयतोमिति प्रोचः अतेयतोमिति प्रोचः इति च परन्तप एति च परन्तप ननेति च परन्तप निराशा प्रत्येत्य गोपानिराशा प्रत्येत्य गोपानिराशा प्रत्येत्य कृष्णरामयोः कृष्णरामयोः नतेयतोमिति प्रोचः ननेति च परन्तप गोपानिराशा प्रत्येत्य कृष्णरामयोः तदुपाकर्ण्य भगवान् तदुपाकर्ण्य भगवान् जगदीश्वरः रहस्य जगदीश्वरः जहार पुनर्गोपान् याजहार पुनर्गोपान् दर्शयल्लौकिकीं गतिम् दर्शयल्लौकिकीं गतिम् तदुपाकर्ण्य भगवान् रहस्य जगदीश्वरः याजहार पुनर्गोपान् दर्शयल्लौकिकीं गतिम् माम्यापयत पत्नीभ्यः माम्यापयतपत्नीभ्यः दर्शनमागतम् ससङ्कर्षणमागतम् आस्यन्ति कामम् अन्नं वः दास्यन्ति कामम् अन्नं वः धामयुषिता धिया स्निग्धामयीषिता धिया माम्यापयतपत्नीभ्यः ससङ्कर्षणमागतम् दास्यन्ति कामम् अन्नं वः स्निग्धामयीषिता धिया पातपत्नीशालायाम् प्रत्वाचपत्नीशालायाम् आसीना स्वलङ्कृता दृष्टासीनास्वलङ्कृताः द्विजसतीर्गोपाः नत्वाद्विजसतीर्गोपाः पिता इदमब्रुवन् प्रसिद्धायमब्रुवन् तत्त्वाचपत्नीशालायाम् दृष्ट्वासीनास्वलङ्कृताः नत्वाद्विजसतीर्गोपाः प्रसिद्धा इदमब्रुवन् नमो विप्रपत्नीभ्यः नमो विप्रपत्नीभ्यः वचांसि नः गोधतवचांसि नः
विदूरे चरता विदूरे चरता विदूरे चरता कृष्णेन इहेशिता वयम् कृष्णेन इहेशिता वयम् कृष्णेन इहेशिता वयम् नमो गो विप्रपत्नीभ्यः विमोचनवचांसिनः विदूरे चरता कृष्णेन इहेशिता वयम् आचारयन् स गोपालैः आचारयन् च गोपालैः आचारयन् च गोपालैः रामो दूरमागतः रामो दूरमागतः रामो दूरमागतः तस्य तस्यान्नम् बुभुक्षितस्य तस्यान्नम् अनुगस्य प्रदीयता सानगस्य प्रदीयताम् सानगस्य प्रदीयताम् आचारयन् च गोपालैः स रामो दूरमागतः बुभुक्षितस्य तस्यान्नम् सानगस्य प्रदीयताम् अच्युतमुपायातम् शुद्धाच्युतमुपायातम् यं तद्धर्शनोत्सुकाः नित्यं तद्दर्शनोत्सुकाः नित्यं तद्दर्शनोत्सुकाः तथा क्षिप्तमनसः तथा क्षिप्तमनसः तथा क्षिप्तमनसः दुर्जातसम्भ्रमाः वज्रातसम्भ्रमाः वज्रातसम्भ्रमाः शुद्धाच्युतमुपायातम् नित्यं तद्दर्शनोत्सुकाः तत्कथा क्षिप्तमनसः वज्रातसम्भ्रमाः चतुर्विधं बहुगुणम् चतुर्विधं बहुगुणम् चतुर्विधं बहुगुणम् समादाय भाजनैः अन्नमादाय भाजनैः अन्नमादाय भाजनैः अभिसस्रुः प्रियं सर्वाः अभिशस्त्रप्रियं सर्वाः अभिशस्त्रप्रियं सर्वाः समुद्रमिव निम्नगाः समुद्रमिवनिम्नगाः चतुर्विधं बहुगुणम् अन्नमादाय भाजनैः अभिशस्त्रप्रियं सर्वाः समुद्रमिव निम्नगाः विद्यमानापतिभिः विषज्यमाना पशुभिः विषज्यमाना पशुभिः मातृभिर्बन्धुभिः सुतैः भ्रातृभिर्बन्धुभिः सुतैः भ्रातृभिर्बन्धुभिः सुतैः भगवती उत्तमश्लोके भगवते उत्तमश्लोके भगवते उत्तमश्लोके दीर्घश्रुतधृताशयाः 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 विषज्यमानाः पतिभिः भ्रातृभिर्बन्धुभिः सुतैः भगवती उत्तमश्लोके दीर्घश्रुतधृताशयाः नोपवने अशोक नमोपवने अशोक नमोपवने अशोक पल्लवमण्डिते नवपल्लवमण्डिते नवपल्लवमण्डिते वृन्दं वृतं गोपैः विचरन्तं मृतं गोपैः विचरन्तं मृतं गोपैः आग्रजं ददृशु स्त्रियः सागरं ददृशस्त्रियः सागरं ददृशस्त्रियः यमुनापवने शोक नवपल्लवमण्डिते विचरन्तं मृतं गोपैः सागरं ददृशस्त्रियः कामं हिरण्यपरिधिं वनमाल्यबर्हधातु प्रवालनटवेषमनुव्रतांसे
श्यामं हिरण्यपरिधिर्मणमाल्यवर्णधातुप्रवालनटवेशमनुव्रतांसे श्यामं हिरण्यपरिधिर्मणमाल्यवर्णधातुप्रवालनटवेशमनुव्रतांसे न्यस्तहस्तमितरेण धुनानमब्जम् विन्यस्तहस्तमितरेण धुनानमब्जम् विन्यस्तहस्तमतिरेण धुनानमब्जम् कर्णोत्पलालककपोलमुखाब्जहासम् कर्णोत्पलालकपोलमुखाब्जहासम् कर्णोत्पलालकपोलमुखाब्जहासम् श्यामं हिरण्यपरिधिर्मणमाल्यवर्णधातुप्रवालनटवेशमनुव्रतांसे विन्यस्तहस्तमितिरेण धुनानमब्जम् कर्णोत्पलालकपोलमुखाब्जहासम् रायश्रुतः प्रियतमोदय कर्णपूरैः प्रायश्रुतप्रियतमोदय कर्णपूरैः प्रायश्रुतप्रियतमोदय कर्णपूरैः निमग्नमनसः तम् अताक्षिरन्ध्रैः यस्मिन् निमग्नमनसः तम् अताक्षिरन्ध्रैः यस्मिन् निमग्नमनसः तम् अताक्षिरन्ध्रैः अन्तः प्रवेश्य सुचिरं परिरभ्यतापम् अन्तः प्रवेश्य सुचिरं परिरभ्यतापम् अन्तः प्रवेश्य सुचिरं परिरभ्यतापम् राज्ञं यथाभिमतयो विजहुर्नरेन्द्र भाग्यं यथाभिमतयो विजहुर्नरेन्द्र भाग्यं यथाभिमतयो विजहुर्नरेन्द्र ध्यायश्रुतप्रियतमोदय कर्णपूरैः यस्मिन् निमग्नमनसः तम् अताक्षिरन्ध्रैः अन्तः प्रवेश्य सुचिरं परिरभ्यतापम् राज्ञं यथाभिमतयो विजहुर्नरेन्द्र तथा त्यक्तसल्वाषाः आसथा त्यक्तसर्वासाः मुक्ता आत्मदिदृक्षया प्राप्ता आत्मदिदृक्षया ज्ञाय अखिलदृग्द्रष्टा विज्ञाय अखिलदृग्द्रष्टा विज्ञाय अखिलदृग्द्रष्टा आहः प्रहसिताननः प्रहसिताननः तास्तथा त्यक्तसर्वासाः प्राप्ता आत्मनिदृक्षया विज्ञाय अखिलदृग्द्रष्टा प्रहसिताननः आगतं वो महाभागा स्वागतं वो महाभागा स्वागतं वो महाभागा यतां करवाम किम् आस्यतां करवाम किम् आस्यतां करवाम किम् नोदिदृक्षया प्राप्ता इन्नादिदृक्षया प्राप्ता इन्नादिदृक्षया प्राप्ता अन्नमिदं हि वः उपपन्नमिदं हि वः उपपन्नमिदं हि वः स्वागतं वो महाभागा आस्यतां करवाम किम् यन्नादिदृक्षया प्राप्ता उपपन्नमिदं हि वः बद्धामयि कुर्वन्ति अन्वद्धामयि कुर्वन्ति अन्वद्धामयि कुर्वन्ति सदा स्वार्थदर्शनाः कुशलाः स्वार्थदर्शनाः कुशलाः स्वार्थदर्शनाः ऐकुक्यव्यवहिताम् अहेतुक्यव्यवहिताम् अहेतुक्यव्यवहिताम् किम् आत्मप्रिये यथा भक्तिम् आत्मप्रिये यथा भक्तिम् आत्मप्रिये यथा अन्वद्धामयि कुर्वन्ति कुशलाः स्वार्थदर्शनाः
बुद्धिमनस्वात्मा तारापत्यधनादयः संपर्कात् प्रिया आसन् ततः कोऽन्वपरः प्रियः प्राणबुद्धिमनस्वात्मा तारापत्यधनादयः यत्सम्पर्कात् प्रिया आसन् ततः कोऽन्वपरः प्रियः या तदेव यजनम् तयोः द्विजातयः सत्रं पारयिष्यन्ति अस्माभिः गृहमेधिनः अज्ञ ऊचुः इमं विभोर्हति भवान् गतितुं नृशंसम् यं कुरुष्व निगमं तव पादमूलम् सत्यं कुरुष्व निगमं तव पादमूलम् प्राप्ता वयं तुलसीदाम पदावशिष्टम् एषैर्निवोढुमतिलङ्घ्य समस्तबन्धून् पत्न्यवोचुः एवं विभोर्हति भवान् गतितं नृशंसम् सत्यं कुरुष्व निगमं तव पादमूलम् प्राप्ता वयं तुलसीदामपदावशिष्टम् एषे निवोढमतिलङ्घ्य समस्तबन्धून् गृह्णन्ति नो न पतयः पितरौ सुताया भ्रातृबन्धुसुहृद कुत एव चान्ये तस्माद् भवत्प्रपदयो पतितात्मनां नो नान्या भवेत् गतिररिन्दम तद्विधेहि श्रीभगवानुवाच द्रोणाभ्यसूयेरन्
देवाप्यनुमन्वते देवाप्यनुमन्वते श्रीभगवानुवाच पतयो नाभ्यसूयेन पितृभ्रातृसुतादयः लोकाश्च मयो वेद देवाप्यनुमन्वते अनुरागाय न प्रीतये अनुरागाय न प्रीतये अनुरागाय संगो नृणामिह लिङ्गसङ्गो नृणामिह लिङ्गसङ्गो नृणामिह मनोमय युञ्जाना तन्मनो मयि युञ्जान तन्मनो मयि युञ्जान आत्माम् अवाप्स्यथ न प्रीतये अनुरागाय ह्यसनसङ्गो नृणामिह तन्मनो मयि युञ्जान अधिरान्मामवाप्स्यथ उवाच श्रीशुकोवाच श्रीशुकोवाच द्विजपत्यस्ता इत्युक्ता द्विजपत्न्यस्ता यवाटं पुनर्गताः यज्ञवाटं पुनर्गताः ये च अनसूयवस्वाभिः ते च अनसूयवस्वाभिः निविसत्रम् अपारयन् स्त्रीभिस्सत्रमपारयन् श्रीशुकोवाच इत्युक्ता द्विजपत्न्यस्ता यज्ञवाटं पुनर्गताः ते च अनसूयवस्वाभिः स्त्रीभिस्सत्रमपारयन् त्रेका विधृता भर्त्रा त्रेका विधृता भर्ता श्रुतं यथा श्रुतम् भगवन्तं यथा श्रुतम् सा उपगुह्य विजहौ हृदा उपगुह्य विजहौ केहं कर्मानुबन्धनम् हेनं कर्मानुबन्धनं तत्रैका विधृता भर्ता भगवन्तं यथा श्रुतं हृदा उपगुह्य विजहौ हेनं कर्मानुबन्धनम् भवानपि गोविन्दः भगवानपि गोविन्दः दैवान्येन गोपकान् तेनैवान्येन गोपकान् दुर्विधेन आशयित्वा चतुर्विधेन आशयित्वा अयं च बुभुजे प्रभुः स्वयं च बुभुजे प्रभुः भगवानपि गोविन्दः तेनैवान्येन गोपकान् चतुर्विधेन आशयित्वा स्वयं च बुभुजे प्रभुः एवं लीला नरवपुः एवं लीला नरवपुः लोकम् अनुशीलयन् त्रिलोकम् अनुशीलयन् मे गोपगोपीनाम् मे गोपगोपीनाम् रूपवाकृतैः रमयन् रूपवाकृतैः एवं लीला नरवपुः त्रिलोकम् अनुशीलयन् मे गोपगोपीनाम् रमयन् रूपवाकृतैः अनुस्मृत्य विप्रास्ते अथानुस्मृत्य विप्रास्ते तप्त
अन्वतप्यन् कृतागसः विश्वेश्वरयोर्याज्ञाम् अहन्मनृविडम्बयोः अनुस्मृत्य विप्रास्ते अन्वदप्यन्कृतागसः यद्विश्वेश्वरयो यान्ताम् अहन्मनृविडम्बयोः दृष्ट्वा स्त्रीणां भगवती भक्तिम् अलौकिकीम् कृष्णे भक्तिम् अलौकिकीम् आत्मानं च तया हीनम् अनुतप्ता व्यगर्हयन् दृष्ट्वा स्त्रीणां भगवती कृष्णे भक्तिमलौकिकीम् आत्मानं च तया हीनम् अनुतप्ता व्यगर्हयन् जन्मनस्त्रिविद्याम् दिग्जन्मनस्त्रिविद्याम् दिग्बहुज्ञताम् दिग्व्रतं दिग्बहुज्ञताम् कुलं धिक्क्रियादाक्ष्यम् भाये त्वधोक्षजे विमुखायेत्तथोक्षते दिग्जन्मनस्त्रिविद्याम् दिग्व्रतं दिग्बहुज्ञताम् दिक्कुलं धिक्क्रियादाक्ष्यम् विमुखायेत्तथोक्षते भगवतो माया नूनं भगवतो माया नामपि मोहिनी योगिनामपि मोहिनी तद्वयं गुरवो नृणाम् यद्वयं गुरवो नृणाम् आर्ते मुह्यामहे द्विजाः स्वार्थे मुख्यामहे द्विजाः नूनं भगवतो माया योगिनामपि मोहिनी यद्वयं गुरवो नृणाम् स्वार्थे मुख्यामहे द्विजाः अहो पश्यत नारीणाम् कृष्णे जगद्गुरौ ग्रन्थभावं यो विद्यन् इत्युपाशान् गृहाभिधान् अहो पश्यत नारीणाम् अपि कृष्णे जगद्गुरो दुरन्तभावं यो विद्यन् प्रत्युपाशान् गृहाभिधान् आसां विजातिसंस्कारः निवासो गुरौ अपि निवासो गुरौ अपि तपो न आत्ममीमांसा शौचं न क्रियाशुभाः आसां विजातिसंस्कारः निवासो गुरौ अपि न तपो नात्ममीमांसा शौचं न क्रियाशुभाः तथापि युक्तमश्लोके तथापि युक्तमश्लोके
योगेश्वरेश्वरे कृष्णे योगेश्वरेश्वरे दृढा न चास्माकम् संस्कारादिदमां संस्कारादिमतामपि शापित्युत्तमश्लोके कृष्णे योगेश्वरेश्वरे भक्तिर्दृढा न चास्माकम् संस्कारादिमतामपि अनुस्वार्थविमूढानाम् अनुस्वार्थविमूढानाम् प्रमत्तानां गृहे हया प्रमत्तानां गृहे हया ओ न स्मारयामास उपवाक्ये सतां गतिः अनुस्वार्थविमूढानां प्रमत्तानां गृहे हया अहो न स्मारयामास गोपवाक्ये सतां गतिः यथा पूर्णकामस्य यथा पूर्णकामस्य अन्यथा पूर्णकामस्य कैवल्याद्यासिषां पतेः कैवल्याद्यासिषां पतेः कर्तव्ये किमस्माभिः ईशितव्ये किमस्माभिः ईशस्यैतद्विडम्बनम् ईशस्यैव विडम्बनम् अन्यथा पूर्णकामस्य कैवल्याद्यासिषां पतेः ईशितव्ये किमस्माभिः ईशस्यैतद्विडम्बनम् स्वान्यान् भजते यं श्रीः तायान् भजतेयं श्रीः हितायान् भजतेयं श्रीः पादस्पर्शाशया सकृत् पादस्पर्शाशया सकृत् आत्मदोषापवर्गेन आत्मदोषापवर्गेन याच्या जनमोहिनी प्रज्ञाञ्चाजनमोहिनी एतान्यान् भजतेयं श्रीः पादस्पर्शाशया सकृत् आत्मदोषापवर्गेन प्रज्ञाञ्चाजनमोहिनी शक्कालः पृथक् द्रव्यम् एषकालपृथग्द्रव्यम् मन्त्रतन्त्ररिद्विजोग्नयः देवता यजमानश्च धर्मश्च यन्मयः धर्मश्च यन्मयः प्रतर्धर्मश्च यन्मयः देशकालपृथग्द्रव्यम् मन्त्रतन्त्रद्विजोग्नयः देवता यजमानश्च प्रतर्धर्मश्च यन्मयः एष भगवान् साक्षात् एष भगवान् साक्षात् स एष भगवान् साक्षात् योगेश्वरेश्वरः विष्णुः योगेश्वरेश्वरः अतो यदिष्वति अशिन्म तातो यदुष्विति अस्न्म ध्यान विद्महे विद्महे
धन्यतमा अहो वयं धन्यतमा ताम्नः तादृशी स्त्रियः येषां नः तादृशी स्त्रियः येषां नः तादृशी स्त्रियः ज्ञायासां मतिर्जाता भक्त्यायासां मतिर्जाता भक्त्यायासां मतिर्जाता अस्माकं निश्चलाहरो अस्माकं निश्चलाहरो अहो वयं धन्यतमा येषां नः तादृशी स्त्रियः भक्त्यायासां मतिर्जाता अस्माकं निश्चलाहरो तुभ्यं भगवते नमस्तुभ्यं भगवते नमस्तुभ्यं भगवते कृष्णाया कुण्ठमेधसे कृष्णाय कुण्ठमेधसे कृष्णाय कुण्ठमेधसे माया मोहितधियः यन्माया मोहितधियः यन्माया मोहितधियः मामकर्मवक्षसु यामनः कर्मवत्ससु यामनः कर्मवत्ससु मामकर्मवर्त्मसु रामः कर्मवत्ससु रामः कर्मवत्ससु नमस्तुभ्यं भगवते कृष्णाय कुण्ठमेधसे यन्माया मोहितधियः रामः कर्मवत्ससु तवेन आद्यः पुरुषः सवैनाद्यः पुरुषः सवैनाद्यः पुरुषः अयो स्वमाया मोहितात्मना स्वमाया मोहितात्मना स्वमाया मोहितात्मना ज्ञातानुभावानाम् अभिज्ञातानुभावानाम् अभिज्ञातानुभावानाम् सुमर्हति अतिक्रमम् छन्दमर्हति अतिक्रमम् छन्दमर्हति अतिक्रमम् सवैनाद्यः पुरुषः स्वमाया मोहितात्मनाम् अभिज्ञातानुभावानाम् छन्दमर्हति अतिक्रमम् स्वागम् अनुस्मृत्य विश्वासम् अनुस्मृत्य विश्वासम् अनुस्मृत्य ते कृतहेलनाः कृष्णे ते कृतहेलनाः कृष्णे ते कृतहेलनाः शिक्षवोऽपि अच्युतयोः ऋक्षवोऽपि अच्युतयोः ऋक्षवोऽपि अच्युतयोः कंसाद् भीता न चाचलन् कंसाद्भीता न चाचलन् कंसाद्भीता न चाचलन् यतिस्वाधमनुस्मृत्य कृष्णे ते कृतहेलनाः विदृक्षवोऽपि अच्युतयोः कंसाद्भीता न चाचलन् श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे मार्गे यज्ञपत्नी उद्धरणं नाम पूर्वार्धे यज्ञपत्नी उद्धरणं नाम पूर्वार्धे यज्ञपत्नी उद्धरणं नाम त्रयोविंशोऽध्यायः त्रयोविंशोऽध्यायः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे